अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। बिहार विधानसभा निर्वाचन परिणामे एनडीए इत्येतया संयुत्या अवाप्तं प्रचण्डं बहुमतं। भाजपा इत्येतत् दलं जातं सर्वतः बृहद्दलं तत्र। भाजपा इत्येतस्य मुख्यालये स्वीये सम्बोधने प्रधानमन्त्री मोदी उक्तवान् प्रचण्ड जयं प्रदाय बिहारस्य जनतया अद्भुतं प्रदर्शनं विहितं। तदनुसारेण अव्यवस्थायुतान् शासनसिद्धान्तान् न्यक्कृतवती बिहारस्य जनता। बिहार विधानसभा निर्वाचन परिणामात् परं नवदिल्लीतः पटनानगरं यावत् हर्षस्य वातावरणम्। ऐतिहासिकजयमालक्ष्य एनडीए इत्यस्य नेतारः उक्तवन्तः जयः एषः प्रधानमन्त्रिणः मोदिनः नीतीशकुमारस्य जनहितनीतीनां विजयः। बिहारस्य आकाङ्क्षाणाम् आशानां च जयः एषः। भगवतः बिरसा मुण्डावर्यस्य जन्म जयन्त्यवसरः नाम जनजातीय गौरवदिवसः अद्य। दिवसविशेषमालक्ष्य प्रधानमन्त्री नरेन्द्र मोदी गुजरातराज्ये 700,900 कोटिरूप्यकसमन्वितानां परियोजनानां कुर्यात् समुद्घाटनम्। सूरतनगरे निर्मीयमाणस्य बुलेट् रेल स्थात्रस्य अपि कुर्यात् निरीक्षणम् असौ। अथ नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र ह्यः प्रभृति समारब्धं 40तमम् अन्ताराष्ट्रियं वाणिज्यमेलकम्। केन्द्रीयवाणिज्योद्योगराज्यमन्त्रिणा एतस्य मेलकस्य विहितम् औपचारिकम् उद्घाटनम्। नवम्बर् मासस्य 27 यावत् समायोजयिष्यमाणस्य एतस्य व्यापारमेलकस्य विषयः अस्ति एकं भारतं श्रेष्ठं भारतम् इति। साम्प्रतं वार्ताः विस्तृतीकृताः। बिहार विधानसभा निर्वाचन परिणामे एनडीए इत्येतया संयुत्या प्रचण्डं बहुमतम् अवाप्तमस्ति। भाजपा इत्येतत् दलं वस्तुतः तत्र सर्वतः बृहद्दलं जातम्। भाजपा इत्येतस्य मुख्यालये स्वीये सम्बोधने प्रधानमन्त्री मोदी उक्तवान् यत् प्रचण्ड जयं प्रदाय बिहारस्य जनतया तावत् अद्भुतं प्रदर्शनं विहितमस्ति। तदनुसारेण बिहारस्य जनता अव्यवस्थायुतान् शासनसिद्धान्तान् सर्वतः न्यक्कृतवती इति। बिहार विधानसभायाः परिणामाः समुद्घोषिताः। एतस्मिन् क्रमे एनडीए इत्येतस्याः संयुतेः अनेके प्रत्याशिनः विजयं समधिगतवन्तः। तत्रैव महासंयुतिः पराजयं स्वीयं स्वीकृतवती। तारापुर विधानसभा क्षेत्रात् उपमुख्यमंत्री सम्राट चौधरी इत्यसौ तत्र विजयं सम्प्राप्तवान्। अपरत्र लखीसराय क्षेत्रात् उपमुख्यमंत्री विजय सिन्हा अपि सफलताम् अधिगतवान्। तावत् अलीनगर विधानसभा क्षेत्रात् लोकगायिका मैथिली ठाकुरः स्वीयेन विजयेन समं स्वीयां राजनीतियात्रां समारब्धवती। एतेन सहैव झञ्झारपुर विधानसभासनात् बिहारराज्यस्य पूर्वमुख्यमन्त्रिणः डॉक्टर जगन्नाथमिश्रस्य पुत्रः अथ भाजपा इत्येतस्य दलस्य प्रत्याशी नीतीशमिश्रः विजयं सम्प्राप्तवान्। अवधातव्यमस्ति यत् 1,95,90 वर्षात् अनन्तरम् अधिकं मतदानं समङ्कितं बिहारराज्ये। अथ तत्र महिलानां सहभागिता अपि अधिका दृष्टा। बिहार विधानसभा निर्वाचन परिणामेन सह षड्राज्यानाम् अथ एकस्य केन्द्रशासितप्रदेशस्य नाम जम्मूकश्मीरप्रदेशस्य आहत्य 8 विधानसभासनानाम् उपनिर्वाचनस्य परिणामाः ह्यः एव समुद्घोषिताः। तावत् सर्वेषाम् 8 विधानसभासनानाम् उपनिर्वाचनार्थं नवम्बर् मासस्य 11 दिनाङ्के मतदानं सञ्जातमासीत्। येषु केन्द्रशासितप्रदेशस्य जम्मूकश्मीरस्य 2 अथ झारखण्ड पञ्जाब राजस्थान ओडिशा तेलंगाना मिजोरम राज्यानाम् 1 विधानसभासनं सम्मिलितमस्ति। अवधातव्यमस्ति यत् जम्मूकश्मीरप्रदेशे पीपुल्स डेमोक्रेटिक पार्टी इत्येतेन दलेन बडगाम क्षेत्रस्य एकस्मिन् आसने अथ भारतीय जनता पार्टी इत्येतेन दलेन नगरोटा क्षेत्रस्य आसने स्वविजयपताका उत्तोलिता। तत्रैव झारखण्डस्य घाटशिला क्षेत्रस्य विधानसभासने जाते उपनिर्वाचने झारखण्ड मुक्तिमोर्चा इत्येतस्य दलस्य प्रत्याशी स्वकं विजयं समङ्कितवान्। अपरत्र मिजोरम राज्यस्य डम्पाक् क्षेत्रस्य कृते जाते उपनिर्वाचने मिजो नेशनल फ्रंट इत्येतत् दलं सफलतां समर्जितवत्।
एतेन सहैव ओडिशाराज्यस्य नुवापाडा विधानसभासनस्य उपनिर्वाचने भाजपा इत्येतस्य प्रत्याशी विजयं सम्प्राप्तवान्। एतन्मध्ये पञ्जाबराज्ये तरनतारन क्षेत्रस्य विधानसभायाः उपनिर्वाचने आम आदमी पार्टी इत्येतस्य प्रत्याशी विजयी अभवत्। उपनिर्वाचनस्य क्रमे राजस्थानराज्यस्य अन्ताक्षेत्रस्य उपनिर्वाचने कांग्रेसदलस्य प्रत्याशी अपि तत्र विजयी अभवत्। तेलंगानाराज्यस्य राजधान्याः हैदराबादनगरस्य जुबली हिल्स इत्याख्ये विधानसभासने सञ्जाते उपनिर्वाचने कांग्रेसदलस्य प्रत्याशी तावत् विजयं समधिगतवान्। प्रधानमन्त्री नरेन्द्र मोदी भगवतः बिरसा मुण्डा इत्येतस्य सार्धैकशततमे जयन्त्यवसरे गुजरातराज्यस्य नर्मदा जनपदस्य डेडियापाड़ा क्षेत्रस्य भ्रमणम् अद्य कुर्यात्। अत्रावसरे प्रधानमन्त्री 97-शतकोटिरूप्यकसमन्वितानां विविधानाम् आधारभूतावसंरचनानां विकासपरियोजनानाम् अपि उद्घाटनम् अथ शिलान्यासं कुर्यात्। तदनु प्रधानमन्त्री नर्मदा जनपदस्य देवमोगरा मन्दिरे पूजनमपि समाचरेत्। एतेन सहैव प्रधानमन्त्री नरेन्द्र मोदी प्रधानमन्त्री जनजात्यादिवासी न्याय महाभियानस्य अर्थात् पीएम जनमन इत्याख्यस्य अथ डीए जागुवा इत्याख्यस्य नाम धरती आबा जनजातीय ग्राम उत्कर्ष अभियान इत्येतस्य अन्तर्गतं निर्मितानां 1,00,000 गृहाणां गृहप्रवेशसम्बद्धे कार्यक्रमे भागमपि गृह्णीयात्। अद्य अखिले अपि देशे जनजातीय गौरव दिवसः समाचर्यमाणः अस्ति। स्वातन्त्र्यवीरेषु महनीयः आदिवासी समुदायस्य श्रेष्ठः नेता च बिरसा मुण्डा इत्यसौ नवम्बर मासस्य 15 दिनाङ्के 75-अधिक-1800तमे वर्षे जन्म अलभत। वस्तुतः तस्य जन्मजयन्ती दिवसस्य अनुषङ्गेण भारतस्य जनजातीय संस्कृतेः परम्पराणां लोककथानाम् अथ वीरतागाथानां च तत्र अत्यन्तं प्रसिद्धिः अस्ति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे प्रशासनेन एतस्य गौरवपूर्णस्य रिक्थस्य संरक्षणाय अनेकयोजनाः समारब्धाः। स्वतन्त्रतायाः आन्दोलने जनजातीयसमाजस्य योगदानं सर्वसमक्षं समानेतुं देशे 11 जनजातीय स्वातन्त्र्यवीराणां नामानि आधृत्य सङ्ग्रहालयानां निर्माणमपि जायमानम्। एतेषु 4 सङ्ग्रहालयाः रांची, छिन्दवाड़ा, जबलपुर, रायपुर इत्येतेषु क्षेत्रेषु पूर्वमेव उद्घाटितं गताः। वस्तुतः एतेषाम् उपक्रमाणां माध्यमेन प्रशासनं न केवलं जनजातीय गौरवं पुनरुज्जीवयति, प्रत्युत युवानः एवंविध समृद्धरिक्थैः संयुक्ताः भवेयुः एतदर्थमपि प्रयासं करोति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ह्यः बालदिवसस्य अवसरे अनेकविद्यालयानां बहुविधसंस्थानां च बालान् सम्मिल्य संवादं समाचरितवती अथ तान् बालान् पुरस्कृतवती अपि। तावत् सम्बद्धेव कार्यक्रमे एवंविधे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या उक्तवती यत् भारतं सततं विकासपथे समारूढम् अथ बालाः एव वस्तुतः भारतस्य भविष्यस्वरूपाः इति। आज भारत आगे बढ़ रहे हैं क्योंकि ये बच्चों को ज़्यादा ध्यान दिया जाता है, बच्चों को बनाया जाता है। कहा जाता है जो स्कूल कॉलेज जो होता है वो मनुष्य बनाने का, मनुष्य जैसे मनुष्य बनाने का कारखाना होता है। ऐसे बनाना चाहिए कि बच्चे कमज़ोर नहीं, मजबूत हो। आगे जाके उनके कंधों पे जो रेस्पॉन्सिबिलिटी दिया जाएगा उसी रेस्पॉन्सिबिलिटी को उसको ढो सके, आगे बढ़ा सके। उपराष्ट्रपतिः सीपी राधाकृष्णन् इत्यसौ ह्यः नवदिल्लीस्थिते यशोभूमि इत्याख्ये क्षेत्रे रोटरी तेजस विंग्स ऑफ चेंज इत्येतस्य कार्यक्रमस्य उद्घाटनं विहितवान्। त्रिदिवसीये एतस्मिन् कार्यक्रमे उपराष्ट्रपतिः उक्तवान् यत् भूयोऽपि 14 संख्याकाः प्रतिनिधयः रोटरी इत्येतस्य सेवार्थम् अधुना संलग्नाः सन्ति। अत्र क्रमे उपराष्ट्रपतिः रोटरी इत्येतस्य जनस्वास्थ्य साक्षरता स्वच्छजल पर्यावरण संरक्षण शान्तिस्थापना क्षेत्रेषु जातं योगदानमपि भृशं प्रशंसितवान्। Whether it is Swachh Bharat, Beti Bachao, Beti Padhao or Har Ghar Jal, every national mission gains strength from grassroots participation of Rotary's involvement in these and similar initiatives reflects the power of collaboration between the governance and the community spirit. Their enduring commitment to humanity reminds us
that even small acts of service can create great waves of transformation. नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र ह्यः प्रभृति चतुश्चत्वारिंशत्तमम् अन्ताराष्ट्रियं वाणिज्यमेलकं समारब्धम्। नवम्बर् मासस्य 27 दिनाङ्कं यावत् समायोजयिष्यमाणस्य एतस्य व्यापारमेलकस्य विषयः अस्ति एकं भारतं श्रेष्ठं भारतम् इति। एतस्मिन् वाणिज्यमेलके एकतायाः विविधतायाः च लक्ष्याभ्यां सह सर्वं समाचर्यमाणमस्ति। केन्द्रीय वाणिज्योद्योग राज्यमन्त्री जितेन्द्र प्रसादः एतस्य मेलकस्य औपचारिकम् उद्घाटनं विहितवान्। तावत् उद्घाटनसमारोहं सम्बोधयन् केन्द्रीय वाणिज्योद्योग राज्यमन्त्री जितेन्द्र प्रसादः निरूपितवान् यत् एतत् मेलकं न केवलं भारतस्य प्रत्युत दक्षिणेशिया महाद्वीपीय क्षेत्रस्य एकः उदीयमानः कार्यक्रमः अस्ति इति। जो ट्रेड फेयर है ये सिर्फ भारत नहीं मगर मैं कह सकता हूँ साउथ एशिया का एक बहुत बड़ा इवेंट बन के उभरा है इन वर्षों में। भारत मंडपम जैसे आइकॉनिक बिल्डिंग में हो रहा है तो ये इसके ट्रेड फेयर के और चार चांद लग जाते हैं और दर्शाता है कि ये नया भारत का आगाज है और ये नई भारत की सोच है जो साकार होते हुए दिख रही है। लॉस एंजलिस इत्याख्ये नगरे 28-द्विसहस्रतमे वर्षे समायोक्ष्यमाणस्य प्रसिद्धस्य ओलिम्पिक प्रतियोगिता विशिष्टस्य आयोजकसमित्या प्रतियोगितायाः समयसूची यथानयं पूर्वत्र प्रकाशिता अस्ति। समयसूच्याम् अत्र प्रत्येकपदकस्पर्धा समायोजनं कदा क्व च भविष्यति इति वैषद्येन विस्तरेण च निबद्धमस्ति। अवधातव्यतथ्यमेतत् यत् 28-द्विसहस्रतमे वर्षे समायोक्ष्यमाणा ओलिम्पिक प्रतियोगिता साम्प्रतं यावत् आयोजितासु ओलिम्पिक प्रतियोगितासु सर्वतः महनीया स्यात् इति प्रोच्यमानमस्ति। वस्तुतः लॉस एंजलिस ओक्लाहामा सिटी इत्याख्यनगरद्वये 18 क्षेत्रेषु 49 उपक्षेत्रेषु 36 संख्याकाः क्रीडाः 51 प्रकारेषु समायोजिताः भविष्यन्ति। प्रतियोगितायाः उद्घाटनसमारोहः 28-द्विसहस्रतमे वर्षे जुलाई मासस्य 14 दिनाङ्के भविष्यति अथ तस्याः समापनसमारोहः तस्मिन् वर्षे जुलाई मासस्य एव 30 दिनाङ्के भविष्यति। ध्यानास्पदमस्ति यत् 28-द्विसहस्रतमे वर्षे समायोक्ष्यमाणे ओलिम्पिक प्रतियोगिता विशेषे एतस्मिन् क्रिकेट क्रीडा अपि योजिता अस्ति यत्र महिलावर्गीया अन्तिमस्पर्धा जुलाई मासस्य 20 दिनाङ्के अथ पुरुषवर्गीया अन्तिमस्पर्धा जुलाई मासस्य एव 29 दिनाङ्के भविष्यति। भारत दक्षिण अफ्रीका देशयोः मध्ये क्रिकेट क्रीडायाः निकषशृङ्खला ह्यः प्रभृति समारब्धा। ध्यातव्यमस्ति यत् एतस्यां निकषशृङ्खलायां द्वे स्पर्धे स्याताम्। तावत् ह्यः प्रथमनिकषस्पर्धायाः आरम्भे नाम प्रथमे दिने कोलकातानगरस्य प्रसिद्धे ईडन् गार्डन्स् इत्येतस्मिन् क्रीडाङ्गणे दक्षिण अफ्रीकादलेन पणकं विजित्य वेल्लकेन पूर्वं क्रीडता स्वीये प्रथमे पर्याये सम्यक् समारम्भे सति अपि 69,100 धावनाङ्काः एव अर्जिताः। भारताय अत्यन्तं भद्रं प्रदर्शनं विदधता तीव्रकन्दुकक्षेपकेन जसप्रीत बुमराह इत्येतेन दक्षिण अफ्रीकीयाः 5 क्रीडकाः बहिष्कृताः। ततः भारतीयदलस्य प्रथमपर्यायः ह्यः एव समारब्धः। प्रथमदिवसस्य क्रीडायाः अन्ते तावत् भारतेन एकक्रीडकहानिपुरस्सरं 37 धावनाङ्काः अर्जिताः। अद्य एतस्याः स्पर्धायाः द्वितीयदिवसे भारतीयं दलं स्वस्थितिं सर्वतः दृढतरां विधातुं प्रयतेत। एतेन सहैव वार्तासंस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनरपि समुपस्थास्यामः। तावत् शुभं मङ्गलं च भूयात्।